कपालभातिं कुर्वन्तु। Exhale the breath rhythmically and inhale also normally. अधिकं ध्यानं प्रश्वास्य भवति। श्वासं बहिर्निस्सारयामः। यदा सर्वमपि बलं श्वास निष्कासने भवति तदा कपालभाति निष्पद्यते। सामान्यरूपेण अभ्यन्तरे गच्छति श्वासः, प्रयत्नेन वयं बहिर्निस्सारयामः। एषः कपालभातिः प्राणायामः। अहं बहुधा वादिशं यत् प्रभाते किं वदनीयं, नववादनपर्यन्तं परिसरे अस्मिन् आचार्यकुले का भाषा वदनीया, संस्कृतं वदनीयं। तदर्थं प्रयत्नं विहितव्यं। विना प्रयत्नेन किमपि न निष्पद्यते। जीवने किमपि न निष्पद्यते। Without hard work we can not do anything in our life. Hard work, this is first step. Each and every field, कोई भी लाइफ का आपका फील्ड है, एजुकेशन है, हेल्थ, एग्रीकल्चर है, इंडस्ट्री है, पॉलिटिक्स है, हार्ड वर्क, पुरुषार्थ। डोंट स्टॉप इट, डू कंटिन्यूअसली मिनिमम 5 minutes। यदि अभ्यास न वर्तते चेत् करणीयम्। शताधिकवारम् अहम् अवादिशं भो भाषायाः अभ्यासः, आङ्ग्लभाषायाः अभ्यासः, संस्कृतभाषायाः अभ्यासः, मातृभाषायाः अभ्यासः, तथा च अस्माकं भाषा सुस्पष्टा भवेत्, परिष्कृता भवेत्। हमारी भाषा परिष्कृत होनी चाहिए। हम हिंदी भी बात करते हैं तो हिंदी में ऐसे नहीं कि पश्चिम उत्तर प्रदेश वाले इधर बोलते हैं अरे भाई किंघे को जा रहा है, हरियाणा वाले बोलते हैं कड़े जा रहा है, फिर कहीं बोलते हैं कठे, कुछ भी बोलते हैं। आपकी भाषा परिष्कृत होनी चाहिए। क्या बोला मैंने, भाषा कैसे होनी चाहिए बोलो, परिष्कृत, सुसंस्कृत। कुर्वन्तु अधुना तो प्राणायामम् संस्कृतम अपि वदन्ति चेत् परिष्कृतं वदन्तु, हिंदी भाषां वदन्ति। जब आप राष्ट्रभाषा है हमारी हिंदी,